लक्षणकारिभ्यश्च। तत्सूत्रम् अभवत् खलु? सेना चातुरार्थिकपर्यन्तं गतम्। ओ किमस्ति सूत्रम्? बहु अग्रे गतम्। एतत् सर्वं रैट् रैट्। तर्हि भवती प्रार्थनां करोतु आरम्भम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। उदीचाम् इन् कुतः ध्वनिः श्रूयते? म्यूट् कुर्वन्तु। यदि गृहे ध्वनिः अस्ति चेत् म्यूट् करोतु, अन्यथा ओन् स्थापयतु, चिन्ता नास्ति। गृहे ध्वनिः अस्ति चेत् म्यूट् प्लीस्। आम्, अग्रे गच्छामः। किं सूत्रम्? उदीचामिञ् इति सूत्रम्। उदीचाम् इञ्। पूर्वसूत्रस्य किञ्चित् विस्तारः अत्रापि। सेनान्तलक्षणकारिभ्य इञ् स्यात् इति तत्र पूर्णम् अनुवर्तते। किम् अनुवर्तते? सेनान्तलक्षणकारिभ्यः इति अत्रापि अनुवर्तते। पूर्वसूत्रात् सेनान्तलक्षणकारिभ्यः इति अत्र अनुवर्तते। सेनान्तलक्षणकारिभ्यः इञ् इति सूत्रार्थः स्पष्टः। तत्र उदीचां मते पश्यतु, बालमनोरमायां सूत्रार्थः दत्तः अस्ति। सेनान्तलक्षणकारिभ्यः इञ् सेनान्तलक्षणकारिभ्यः इञ् स्याद् उदीचां मते इत्यर्थः। उदीचां मते, उदीच्य दिशायां ये आचार्याः निवसन्ति, उदीच्य भागस्य आचार्याणां मते सेनान्त लक्षण तथा शिल्पिवाची शब्देभ्यः किं भवति? शिल्पवाची प्रातिपदिकेभ्यः अपत्यार्थे इञ् प्रत्ययः भवति इति तस्य आशयः। इञ् प्रत्ययः अयं तृतीयः प्रत्ययः न। इतः पूर्वं तु वयं पठितवन्तः सेनान्तलक्षणकारिभ्यश्च इति सूत्रेण एण्य इति ण्यप्रत्ययः एभ्यः ण्यप्रत्ययः तु पूर्वं विहितः। तद्विहाय इदानीम् उदीच्य देशे तत्रत्य किम् आचार्याणां मते तत्र इञ् प्रत्ययः भवति इति तत्र आशयः। तर्हि तत्र वायुः केवलं मम स्क्रीन् मध्ये वाति, गृहस्य अन्तः वायुः नास्ति इति फैन् अहं कृतवान्। स्क्रीन् मध्ये तु बहु वायुः दृश्यते। तत्र नारिकेलवृक्षे बहु वायुः दृश्यते, परन्तु मम गृहस्य अन्तः वायुः नास्ति। एकनिमेषं क्षम्यताम्, अहं किञ्चित् इञः। तर्हि कथं भवति? इञ् प्रत्ययः भवति चेत् कथं भवति रूपम् इति पश्यतु। तत्र तत्र अधिकं विवरणं करणीयं नास्ति। सेनान्तलक्षणकारिभ्यः इति अनुवर्तते, तस्य अपत्यं तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परश्च। एतत् पूर्वं यदा उक्तं तथैव। तत्र किमस्ति? तत्र उदाहरणं हारिषेणिः इति उदाहरणं। हारिषेणिः
हरिषेणिः इत्यत्र किमस्ति? हरिषेणिः इति हरिषेणः तस्य अपत्यम् इत्यर्थे, हरिसेनः इति तत् पूर्वं भवन्तः जानन्ति, तत् सर्वम् उक्तं मया। हरिषेण इति भवति, सकारस्य षत्वं भवति, तदपि ह्यः उक्तवान्। तत्र एति संज्ञायाम् इति षत्वं भवति। तर्हि हरिषेणः तस्य अपत्यम् इत्यर्थे इञ् प्रत्ययः। हरिषेणः, हरिषेण इञ्। हरिसेन इति अस्ति मूलशब्दः, तस्य षकारः भवति, षकाराधारेण अत्र नकारस्य नकारः अपि भवति, तर्हि हरिषेण इति भवति। सेनान्तशब्दः अस्ति, सेन इति शब्दः अन्ते अस्ति, हरिसेनः, हरिसेन, नकारस्य णत्वं, सकारस्य षत्वं, हरिषेण इञ्। हारिषेण आदिवृद्धि, हारिषेण, यस्य च इति अकारलोपः, हारिषेण इ हारिषेणि, हारिषेणि इति प्रातिपदिकं, सुप्रत्यय ऋत्वे विसर्गे हारिषेणिः इति। हारिषेणिः इति भवति। तत्र अग्रिमं रूपमस्ति, किमस्ति तत्र? लाक्षणिः, लाक्षणिः, लाक्षणिः इति रूपं। लाक्षणी इति शब्दस्य किं भवति? लाक्षणी इति कथं भवति? लाक्षणी इति लक्षणशब्दः, लक्षणशब्दस्य लक्षणशब्दात् लक्षणस्य अपत्यम् इत्यर्थे लाक्षणी। लक्षणो नाम कश्चन, तस्य अपत्यं लाक्षणी, समानप्रक्रिया इञ्। अग्रे किमस्ति? अग्रे किमस्ति? तन्तुवायिः इति, तन्तुवायः, तन्तुवायस्य अपत्यम् इत्यर्थे इञ् प्रत्ययः, तन्तुवायस्य अपत्यम्, तन्तुवायस्य अपत्यम् इत्यर्थे इञ् प्रत्ययः। आदिवृद्धि तान्तुवाय इ, यस्येति च इति अकारलोपः, तान्तुवाय इ तान्तुवायि, तान्तुवायि, सुप्रत्यय ऋत्वे विसर्गे तान्तुवायि, तान्तुवायिः इति रूपम्। तदनन्तरं तत्र अस्ति कौम्भकारिः इति, कुम्भकारस्य अपत्यम् इत्यर्थे कौम्भकारिः, कुम्भकारस्य अपत्यं, कुम्भकार इञ् आदिवृद्धि भवति चेत् कौम्भकार, कौम्भकार इ, यस्येति च इति अकारलोपः, कौम्भकार इ कौम्भकार। नापितात्तु परत्वात् भिन्नेव भवति इति उक्तम्। नापितशब्दः, नापितशब्दात् किं भवति? नापितशब्दात् परत्वात्, नापितस्य अपत्यमिति विग्रहः, नापितस्य अपत्यमिति विग्रहे तत्र किं भवति? तस्य फिञ् प्रत्ययः भवति परत्वात्, एतद् द्वयं मिलित्वा आगच्छति, कारणं स शब्दः तिकादिगणेभ्यः अस्ति, तिकादिगणे अस्ति इति कृत्वा तेन तत्र फिञ् प्रत्ययः भवति, तेन परत्वात्, नापितात् तु परत्वात् फिञेव भवति, फिञ् प्रत्ययः भवति इत्याशयः तत्र। तिकादिगणे अस्ति सः शब्दः, नापितशब्दः तिकादिगणे पठितः शब्दः, तेन कारणेन तत्र इञ् इति तस्य अग्रिमसूत्रे तिकादिभ्यः इति सूत्रेण तस्य फिञ् इत्यस्य बाधा भवति। तेन किं भवति? नापितायनि इति रूपं भवति। फिञ् प्रत्ययः भवति चेत् नापितायनि भवति चेत् आयनादेशः आयनि, नापित आयनि, यस्येति चेत् अकारलोपः नापितायनि इति भवति। तक्ष्णो अण उपख्यानम् इति एकं वार्तिकम्। तक्ष्णः, तक्ष्णः प्राचां मते कारित्वलक्षणः ण्य इति, एकनिमेषः,
अनि प्रकृतिभावात् नटिलोप तक्षणाण उपसंख्यानम् उतीचां मते इति शेषः। अत्र अयं नियमः उतीचाम् आचार्याणां मते अस्ति इति तत्र स्वीकृत्य पठनीयं भवति। तदेव मनोरमकारः वदति तक्षणाण उपसंख्यानम् इति उतीचां मते इति शेषः। अत्र लिखितमस्ति किं कुत्र अस्ति उतीचां मते इति शेषः। अर्थात् अयम् अत्र पूर्ण वार्तिकस्य अर्थः उतीचां मते तक्षणः अण उपसंख्यानम् अण् प्रत्ययः भवति। तक्षण शब्दात् वार्तिकमस्ति उदीच्य आचार्याणां मते किं भवति तक्षण शब्दात् अपर्त्यार्थे अण् प्रत्ययः भवति इति उदीच्याम् आचार्याणां मते। तर्हि तदर्थं तत्र एकम् उदाहरणं तत्र तावदेव वक्तव्यमस्ति किमस्ति तक्षणः अण् वक्तव्यम् इत्यर्थः। शपूर्व इति अनः अकारलोपः अनन्तरं ताक्षणः इति रूपं भवति। शपूर्व हन् धृतराज्ञामणि इति सूत्रं वयं पठितवन्तः। शपूर्व किं शपूर्व हन् धृतराज्ञामणि इति सूत्रं वयं पूर्वं पठितवन्तः। तेन सूत्रेण अत्र अनः अकारलोपः। सो तक्षन् इति शब्दः तक्षन् तक्षणः अपत्यं पुमान् इति विग्रहः। तक्षणः अपत्यं पुमान् तक्षणः अपत्यं पुमान् इत्यर्थे तक्षन् शब्दाद् अनेन वार्तिकेन अण् प्रत्ययः अनेन वार्तिकेन अण् प्रत्ययः अण् प्रत्यये सति तक्षन् अण् आदिवृद्धि नित्तस्ति इति आदिवृद्धि ताक्षन् आ शपूर्व हन् धृतराज्ञामणि इति वयं पूर्वं पठितवन्तः। तेन सूत्रेण अकारलोपः। तर्हि ताक्ष इति भवति। ताक्ष आसीत् अकारस्य लोपः अन् इत्यस्य अकारस्य लोपः अन्तिम अनः अकारस्य लोपः। तर्हि ताक्ष न अ ताक्ष न अ ताक्ष्ण नकारस्य नत्वं ताक्ष्ण नकारस्य नत्वे ताक्ष्ण इति रूपं भवति। ताक्ष्णः पक्षे ताक्षण्यः इत्यपि रूपमस्ति। ताक्षण्यः इत्यपि अस्ति। तत्र किं भवति एकः नियमः अपरनियमः अस्ति यदा तक्षण शब्दात् सेनान्तलक्षणकारिभ्यश्च इति सूत्रेण ण्यप्रत्ययः अपि भवितुमर्हति। ण्यप्रत्ययः भवति चेत् तक्षण ण्य नित् नकारः इत् या तक्षण या आदिवृद्धि ताक्षण या ताक्षणया तत्र नस्तद्धिते इति टिलोपः भवितुमर्हति तक्षण शब्दस्य। परन्तु ये च अभावकर्मणोः इति सूत्रेण तस्य निषेधः। एतत् सूत्रम् अस्माभिः पठितं। ये च अभावकर्मणोः इति सूत्रेण किं भवति तत्र टिलोपस्य निषेधः अनः टिलोपनिषेधः। तेन किं भवति रूपं तत्र तक्षण्य तक्षण्य नकारस्य नत्वे तक्षण्य इति रूपं भवति। ताक्षण्य इति क्षम्यतां आदिवृत्ति ताक्षण्य इति रूपं भवति इति प्रातिपदिकं भवति। ताक्षण्य शब्दात् पुनः सुप्रत्यये रुत्वे विसर्गे ताक्षण्यः इति ताक्षण्य। अग्रे अग्रिमं सूत्रं वयं बहुवारं श्रुतवन्तः तिकादिभ्यः फिञ् इति सूत्रं। वयं द्वित्रि बहुषु स्थानेषु वयम् एतस्य सूत्रस्य उल्लेखं कृतवन्तः प्रक्रियादृष्ट्या। तिकादिगणः तिकादिगणात्
किं भवति तिकादिगणपठितशब्देभ्यः फिञ् प्रत्ययः भवति इत्यर्थः। तिकादिगणपठितशब्देभ्यः किं भवति फिञ् प्रत्ययः भवति। तत्र तिका कितवा इत्यादि शब्दाः सन्ति। तिका कितवा सप्ञा बालशिखा जर षाढ्य सैंधव यमुंद रूप्य यमुंद यामुंद एनि वयं पठितवन्तः। रूप्य ग्राम्य नील अमित्र गोकक्ष कुरु देवरथ तैतिल औरस कौरव्य भौरिकी भौलिकी चौर चौपयत चैतयत शीकयत एवं बहवः शब्दाः भवन्ति। अस्तु, एतेभ्यः शब्देभ्यः तिकादिगणपठितशब्देभ्यः अपत्यार्थे किं भवति तस्य अपत्यम् इति अनुवर्तते। अधिकारः तद्धिताः ज्ञाप्रातिपदिकात्। तर्हि तत्र तिकादिगणपठितशब्देभ्यः अपत्यार्थे फिञ् प्रत्ययः भवति इति सूत्रार्थः। तिकादिगणपठितशब्देभ्यः किं भवति इञः अपवादः एषः। अत इनिति इञस्ति तस्य अपवादः तैकायनी इति अस्ति रूपं। तैकायनी इति फिञ् प्रत्यये फिनि फिनि इत्युक्ते फिञ् प्रत्यये आयन आदेशः। आयन आदेशः तर्हि आयनि इति भवति फिञ् प्रत्ययः। तत्र उदाहरणं तैकायनिः इति उदाहरणं। तिकः नाम कश्चन। तिकः नाम कश्चन तिकस्य अपत्यम्। तिकस्य अपत्यम्। तिकस्य अपत्यम् इत्यर्थे फिञ् प्रत्ययः तिक फिञ्। आयन आदेशः नित्त तैक आयनि। तैक आयनि। तैक आयनि इति भवति। तैकायनि तैक आयनि तैकायनि। तैकायनि तैक आयनि तैकायनि इति यस्य दिशेत्यकारलोपः तैकायनि इति रूपं भवति। अस्तु, अग्रे कौसल्यकार्मार्याभ्यां च इति सूत्रम्। कौसल्यकार्मार्याभ्यां च। कौसल्यकार्मार्याभ्यां च अपत्ये फिञ्। कौसल्य इति शब्दः तत्र तिकादिभ्यः फिञ् प्रत्ययविधायकं सूत्रं। तिकादिभ्यः फिञ् इति सूत्रात् फिञ् इति अनुवर्तते। अत्र विधेयांशः अत्र विधेयवाची अस्ति फिञ् अस्ति। तत्र इञः अपवादः। परमप्रकृतेरेव अयमिष्यते इति एकं वार्तिकम् इति वक्तुं न शक्यते। वार्तिक इव अस्ति वाक्यमस्ति। परमप्रकृतेरेव अयमिष्यते प्रत्ययसन्नियोगेन प्रकृतिरूपं निपात्यते। अत्र प्रत्ययसन्नियोगः अस्ति अर्थात् कौसल्य। वस्तुतः कौसल्य इति कथं भवति कोसलस्य अपत्यम् इत्यर्थे कौसल्य इति भवति रूपं। कथमस्ति कोसलस्य अपत्यम् इत्यर्थे वृद्धोत्कोसलाजदाजान्यम् इति एकं सूत्रम् अग्रे वयं पठामः। वृद्धेत् कोसलाज कोसलाजादान्यम् इति एकं सूत्रमस्ति अग्रे भविष्यति। तेन सूत्रेण वस्तुतः ञ् इति प्रत्ययः तत्र भवति। तेन कौसल्य इति शब्दः भवति। कौसल्य
कर्मार्य शब्दस्यापि एवमेव अस्ति। कर्मार शब्दस्य सेनान्तलक्षणकारिभ्यश्च इति सूत्रेण तत्र कर्मार शब्दः तत्र आगच्छति। कर्मारः इति कश्चन शिल्पी अस्ति कर्मारः। तर्हि कर्मारः इति शब्दात् सेनान्तलक्षणकारिभ्यश्च इति सूत्रेण ण्यप्रत्ययः अपि भवितुम्। परन्तु अत्र किञ्चित् भिन्नः विषयः अस्ति। सः विषयो नाम आचार्यः सूत्रे प्रत्ययसंनियोगेनैव प्रकृतिरूपं निपात्यते। तत्र विषयः कः इत्युक्ते ण्यप्रत्ययः ण्यप्रत्ययान्तः अपि भवितुम् अर्हति अयं शब्दः। एतौ द्वौ शब्दौ। प्रथमशब्दः कौसल्या इति ण्यप्रत्ययान्तः भवितुम् अर्हति। कर्मार्य शब्दः ण्यप्रत्ययान्तः अपि भवितुम् अर्हति। ततः फिञ् प्रत्ययः भूत्वा कौसल्यायनि कर्मार्यायणि इति रूपमपि भवति। चिन्ता नास्ति, भवितुमर्हति। कोसलशब्दात् ण्यप्रत्ययः भवति, य भवति, आदिवृद्धिः भवति, कौसल्य इति रूपनिष्पत्तिः भवति। कौसल्य इति रूपनिष्पत्ति अनन्तरं ततः फिञ् प्रत्ययः भवति। तर्हि कौसल्यायनि इति रूपं प्राप्नोति। एवमेव कर्मारशब्दस्यापि कर्मारस्य अपत्यम् इति अर्थे एवं भवति। परन्तु अत्र समस्या का इत्युक्ते यदि ण्यप्रत्ययः अनन्तरं ण्यप्रत्ययः क्रियते तत्र पुनः अपत्यार्थे प्रत्ययः न भवति। एके गोत्रे इति एकत्र एक एव प्रत्ययः भवति। तर्हि पुनः तस्मात् शब्दात् अपत्यार्थे इति न भवति। अन्यथा युवापत्यम् इत्यर्थे भवति। युवापत्यम् इत्यर्थे भवितुमर्हति। परन्तु अत्र युवापत्यम् इति नास्ति, अत्र अपत्यार्थः अस्ति। तर्हि तथा प्रत्ययः न भवति। प्रत्ययः न भवति इति कृत्वा किं भवति? आचार्यः स्वयमेव प्रकृतिरूपं निपातितवान् अत्र। अर्थात् कौसल्य इति शब्दादेव फिञ् प्रत्ययः भवति इति। कौसल्य शब्दः ण्यप्रत्ययान्तः वा ण्यप्रत्ययान्तः वा इति तस्य प्रक्रिया नास्ति। निपातितः शब्दः अत्र कौसल्य कर्मार्य इति शब्दद्वयम् अत्र निपातितवान् आचार्यः, निपातनं कृतवान्। तेन किं भवति? कोसलस्य अपत्यम् इति अस्ति, परन्तु साक्षात् रूपं कथं भवति? तस्य प्रकृति किं भवति? कौसल्य इति प्रातिपदिकं भवति। तत् प्रातिपदिकस्य प्रकृतिरूपस्य निपातनं कृतवान्, निपात्यते। तदेव परमप्रकृतेरेव अयम् इष्यते। परमप्रकृति नाम कोसल, परमप्रकृति कोसल, मूलप्रकृति कोसलप्रकृतेरेव अयम् इष्यते। परन्तु अत्र किं कृतवान्? प्रत्ययसंनियोगेन अत्र ण्यप्रत्ययान्तशब्दः सूत्रे दत्तः, कर्मार्य इत्यत्र ण्यप्रत्ययान्तशब्दः दत्तः इति प्रत्ययसंनियोगेन किं करणीयं? किं ज्ञातव्यं? प्रकृतिरूपं निपात्यते। अर्थात् कस्मात् प्रकृतेः अस्माभिः प्रक्रिया करणीया इति आचार्यः स्वयमेव सूत्रे दर्शयति। अन्यथा तत्र फिञ् प्रत्ययः अपत्यार्थे प्राप्तुं न अर्हति। यदि वयम् अपत्यार्थे ण्यप्रत्ययान्त प्रक्रियारूपं परिनिष्ठितं रूपं प्रति गच्छामः, परिनिष्ठितरूपं प्रति गच्छामः, तर्हि किं न भवति? तत्र समस्या भवति। तत्र पुनः अपत्यार्थे न भवति। पुनः तत्र कस्मिन् अर्थे भवति? युवापत्यम् इत्यर्थे भवति। परन्तु अस्माकं फिञ् प्रत्ययः तु अपत्यार्थे अस्ति अत्र। तेन कारणेन तत्र समन्वयार्थम् आचार्यः किं कृतवान्? प्रत्ययसंनियोगः कृतः। प्रत्ययसहित रूपं तत्र दर्शितवान्। तेन प्रकृतिरूपम् आचार्येण निपात्यते अत्र। सो वयम् अग्रे गच्छामः। कौसलस्य अपत्यम् इत्यर्थे तर्हि प्रातिपदिकम् इदानीं किं भवति? कौसलस्य अपत्यम् इत्यर्थे कौसल्य इति प्रातिपदिकं भवति अस्माकं। कौसल्य इति प्रातिपदिकं, कौसल्य इति प्रातिपदिकात् कौसल्य इति प्रातिपदिकात् फिञ् प्रत्ययः। कौसल्य फिञ् भवति चेत् आयनि, कौसल्य आयनि, यस्यति च इति अकारलोपः। कौसल्य आयनि, कौसल्यायनि
प्रक्रिया तु समाना अस्ति एतस्य कृते अधिकसमयः इदानीं न करणीयः भवन्तः जानन्ति कौसल्य यत्र यत्र फिञ् भवति फन् भवति फिन् भवति तत् सर्वं भवन्तः जानन्ति कौसल्यायिनी इति रूपं कर्मारस्य अपत्यं कार्मार्यायणि कर्मारस्य अपत्यं कर्मारः शिल्पी कर्मारस्य अपत्यम् इत्यर्थे कार्मार्य शब्दः कार्मार्य शब्दात् कार्मार्य शब्दः निपातितः अस्ति कार्मार्य शब्दः निपातितः तेन कार्मार्य शब्दात् फिञ् प्रत्ययः फिञ् प्रत्ययस्य आयनि इति आदेशः आयनादेशः कार्मार्यायणि इति रूपम् छागवृषयोरपि इति वार्तिकम् छागवृषयोरपि छागो नाम कश्चन वृषो नाम कश्चन तर्हि कौसल्य इति शब्दे किं किं निपात्यते इति केवलं कौतुका तत्र किमस्ति तत्र साक्षात् प्रत्ययः उक्तः तद् कारणेन आचार्यः वदति तत्र एक युट् निपातितः इति वदति तस्य युट् इति वदति कौसलस्य पिञ् तस्य युट् इति तत्र कौसल्य इति यकारः दृश्यते तद् वस्तुतः युट् आगमः अस्ति आगमः सः आगमः अत्र निपातितः युट् कौसल्य युट् कौसल युट् भवति अस्तु अत्रापि एवमेव अस्ति छागवृषयोरपि फिञ् प्रत्ययः भवति फिञ् प्रत्ययः भवति तदनन्तरं किं भवति तत्र आयनादेशः भवति तत्रापि एवं युट् आगमः निपातितः भवति युट् आगमः भवति फिञ् तस्य युट् च वक्तव्यम् इत्यर्थः किमस्ति छागवृषयोः अपि फिञ् प्रत्ययः अपत्यार्थे युट् आगमः च छाग्यायनि वार्ष्यायणी इति रूपद्वयम् छाग्यायनिः वार्ष्यायणिः इति रूपद्वयम् छाग्यायनि छाग्यायनि इति यदा छागः इत्युक्ते भवन्तः जानन्ति वा छागः इत्युक्ते अजः अजः अस्ति छागः छागः इति बकरा तस्य अपत्यमस्ति छाग्यायनि यदि कस्यचित् नाम छागः इति स्थापयति चेत् तस्य अपत्यं छाग्यायनि एवं भवति अन्यथा एवं नास्ति छाग्यायनि इति अस्ति तर्हि अजस्य अपत्यम् इत्यपि अर्थः अस्ति छागः नाम अजः अजस्य अपत्यम् इत्यपि अर्थः अस्ति अथवा छागो नाम कश्चित् तस्यापि नाम तु किमपि स्थापयितुं शक्यते तत्र का चिन्ता अस्ति छागस्य अपत्यं तर्हि छाग युट् आगमः छाग इत्यस्य युट् टित् अस्ति तर्हि अन्ते भवति छाग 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 य यस्येति च इति अकारलोपः छाग्य छाग्य युट् आगमः भवति चेदपि तस्य अकारान्तत्वं न नश्यति आगमः तु तेन सह तिष्ठति यदागमस्तद्गुणीभूताः तद्ग्रहणेन गृह्यन्ते इति परिभाषा परिभाषा वयं परन्तरं पठामः केचन पठितवन्तः केचन न जानन्ति दीर्घपरिभाषा अस्ति तर्हि तस्य छाग इति शब्दस्य अकारान्तत्वं न नश्यति य इति कारणेन तथापि पुनः अकारलोपः छाग्य छाग्यायन छाग्यायनि एवमेवं वृषशब्दः वृषस्य अपत्यं वृषो नाम वृषभः वृषो नाम वृषभः वृषभस्य अपत्यं वार्ष्यायणी वार्ष्यायणी इति प्रसिद्ध ऋषिनाम अस्ति वार्ष्यायणी इति नाम अस्ति
तर्हि यदि वत्सः इति वयं वदामः बचड़ा, उसको भी वार्षायणी बोल सकते हैं। वार्षायणी आ गया घर में, बोला तो लोग सोचे कि कोई मेहमान आ गया इति, तर्हि वो भी विशिष्ट अतिथि विशेषः आगतः इति वार्षायणी, वो भी वत्सः आगतः इति आशयः। तथा अस्ति वार्षायणी। वृषशब्दः, वृषशब्दाद् फिञ् प्रत्ययः युट् आगमः। वृष, वृषस्य अपत्यं वृष, युट् वृषाय, फिञ् फि आयनि। तर्हि वृष य आयनि, आदिवृद्धि वार्ष य आयनि, यस्य च इति अकारलोपः वार्ष य आयनि, वार्ष्य वार्ष्यायनि इति, वार्ष्यायनि नकारस्य णत्वे वार्ष्यायनि इति रूपं भवति। वार्ष्यायणिः सुप्रत्ययरुक्ते विसर्गे वार्ष्यायणिः इति रूपम् इति कौसल्यकर्मार्याभ्यां च इति सूत्रमत्र समाप्तम्। अग्रिमं सूत्रम् अणोद्व्यचः इति सूत्रमस्ति। अणोद्व्यचः, अणोद्व्यचः इति सूत्रे अपत्यार्थे फिञ् प्रत्ययः विधीयते। एतदपि सूत्रम् अस्माभिः पूर्वं पठितवन्तः, दृष्टवन्तः। इञः अपवादः। अणः द्व्यचः इति द्विपदं सूत्रं। फिञ् इति अनुवर्तते, तस्य अपत्यमिति अनुवर्तते। तद्धिताः ज्ञाप्रातिपदिकात् प्रत्ययः परस्य, एतत् सर्वं यथापूर्वं भवति। तत्र किं भवति, तिकादिभ्यः फिञ् इति सूत्रात् फिञ् इति अनुवर्तते। तिकादिभ्यः फिञ् इति सूत्रात् तत्र द्व्यचः, द्व्यचः इत्युक्ते कः अर्थः? द्व्यचः इत्युक्ते अच्द्वय इति, अच्द्वय सहित, अर्थात् यत्र स्वरद्वयं भवति तादृशः शब्दः। तत्र अच्द्वय इति